हरिः ओम् नमस्सर्वेभ्यः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। शब्दसाधुत्वचिन्तनम् इति तृतीयं प्रकरणम् अधीयमानम् अस्ति। अस्मिन् प्रकरणे त्रयः लेखाः अवशिष्टाः। तेषाम् अध्ययनम् अत्र समाप्य अस्य प्रकरणस्य अपि अद्य समापनं कुर्मः। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 82-शततमः पाठः। तत्र आदौ किञ्चित् वक्तुमिच्छामि। भवतां पुस्तके 182 इत्यस्य पाठस्य शीर्षकम् अनुचितरूपेण मुद्रितम् अस्ति। तत्र तदुपरि उञ्छषष्ठः इति किञ्चित् लिखितमस्ति, परन्तु अत्र अयं लेखः पीतः इति शब्दविशिष्टः अस्ति। तत्र शीर्षकम् अनुचितमस्ति। शीर्षकस्य लेखेन सह न कश्चन सम्बन्धः। अतः तत्र भाषापाकः इत्यस्य सम्भाषणसन्देशे मूललेखस्य या लिङ्क् विद्यते सा अपि मया अत्र प्रदर्शिता अस्ति। पीतप्रतिबद्धवत्सः इत्यत्र इति अस्य लेखस्य उचितं शीर्षकम्। अत्र अस्मिन् लेखे पीतः इति शब्दं स्वीकृत्य अस्मिन् विषये किञ्चित् शास्त्रचिन्तनं कृतं वर्तते। पश्यामः। तत्र आदौ रघुवंशे द्वितीये सर्गे विद्यमानं प्रथमं श्लोकं स्वीकृत्य अस्मिन् श्लोके विद्यमानः कश्चन प्रयोगः अस्माकं पुस्तके स्थापितः अस्ति। तत्र अथ प्रजानामधिपः प्रभाते जाया प्रतिग्राहितगन्धमाल्यां वनाय पीतप्रतिबद्धवत्सां यशोधनो धेनुमृषेर्मुमोच इत्यत्र पीतप्रतिबद्धवत्सा इति कश्चन शब्दः विद्यते। पीतप्रतिबद्धवत्सा इत्युक्ते पीतः प्रतिबद्धः च वत्सः। तस्याः धेनोः वत्सः पुत्रः, तेन पुत्रेण दुग्धपानं कृतं, तदनन्तरं तस्य बन्धनम् अपि स्वामिना कृतम्। एतादृशः वत्सः यस्याः सा पीतप्रतिबद्धवत्सा गौः इति आशयः। अत्र पीत तथा प्रतिबद्ध इत्यत्र उभयत्र क्त प्रत्ययः अस्ति। एतौ द्वौ अपि शब्दौ वत्सस्य शिशोः विशेषणरूपेण प्रयुक्तौ स्तः। अत्र प्रतिबद्धः इत्यत्र तु कर्मणि क्त प्रत्ययः विद्यते। स्वामिना प्रतिबद्धः वत्सः। परन्तु पीतः इत्यत्र पीतः वत्सः इति अन्वयः क्रियते। तत्र पानं कृतं दुग्धं पीतवान् सः पीतः वत्सः इति कर्तरिक्तः अस्ति। सामान्यरूपेण तु पीतम् इत्युक्ते क्तप्रत्ययान्तशब्दस्य प्रयोगः कर्मणः निर्देशार्थं भवति। दुग्धं पीतं, जलं पीतं। परन्तु अत्र वत्सः पीतः इत्युक्ते कर्तुः निर्देशार्थं क्तप्रत्ययान्त पीतशब्दस्य निर्देशः कृतः अस्ति। इदानीम् अत्र कर्तरि क्तप्रत्ययः कथं सङ्गच्छते? पापाने इति धातुः गत्यर्थकः नास्ति, अकर्मकः नास्ति, श्लिषादिषु अपि तस्य परिगणं न भवति। अतः गत्यर्थाकर्मकश्लिषशीङ् इत्यनेन सूत्रेण अस्माभिः पूर्वस्मिन् वर्गे इदं सूत्रं दृष्टम्। इत्यनेन सूत्रेण अस्मात् धातोः कर्तरि क्त प्रत्ययः नैव सम्भवति। अतः पीत इत्यस्मिन् शब्दे कर्तरि क्त प्रत्ययः कथं भवेत् इति प्रश्नः। अस्तु,
अन्यः अपि एकः प्रयोगः अभिज्ञानशाकुन्तले चतुर्थे अङ्के दृश्यते। तत्र अयं श्लोकः तत्र चतुर्थे अङ्के विद्यते। पातुं न प्रथमं व्यवस्यति जलं युष्मास्वपीतेषु या। शकुन्तलायाः वर्णनं कृतमस्ति। नित्यं प्रभाते प्रतिदिनम् आदौ वृक्षेभ्यः जलं दत्त्वा तदनन्तरमेव सा जलस्य प्राशनं करोति। यावत्पर्यन्तं वृक्षेभ्यः सा जलं न ददाति तावत्पर्यन्तं सा स्वयमपि जलस्य प्राशनं न करोति। युष्मासु इत्यत्र वृक्षान् प्रति अयं श्लोकः अस्ति। युष्मासु अपीतेषु सा पातुं प्रथमं न व्यवस्यति इति अर्थः। अत्रापि अपीतः इत्यत्र कर्तरिक्तप्रत्ययः विद्यते। पीतः नो चेत् अपीतः वृक्षः इत्युक्ते सः वृक्षः येन जलपानं न कृतम् इति आशयः। अत्रापि सः एव प्रश्नः। पा इति धातुः गत्यर्थकः नास्ति, अकर्मकः नास्ति, श्लिषादिषु न परिगण्यते। तर्हि अस्मात् धातोः कर्तरिक्तप्रत्ययः कथं भवति इति प्रश्नः। अस्तु नाम। किञ्च किरातार्जुनीये भारविना कृते किरातार्जुनीये आदिमः श्लोकः प्रथमः श्लोकः श्रियः कुरूणाम् अधिपस्य पालनिं प्रजासु वृत्तिं यमयुक्तवेदितुं सवर्णलिङ्गी विदितः समाययौ युधिष्ठिरं द्वैतवने वनेचरः इत्यत्र अस्मिन् श्लोके विदितः इत्यत्र अपि विद इति धातोः कर्तरि क्त प्रत्ययः प्रयुक्तः अस्ति। वनेचरः विदितः इत्युक्ते वनेचरः विदितवान् इति अर्थः। अत्रापि विद इति धातुः अदादिगणस्य धातुः गत्यर्थकः नास्ति, अकर्मकः नास्ति। सः व्याकरणं वेत्ति अनेन प्रकारेण सकर्मकरूपेण तस्य प्रयोगः भवति। अतः अकर्मकः नास्ति, गत्यर्थकः नास्ति, श्लिषादिषु न परिगण्यते। तर्हि अत्र पुनः कर्तरिक्तप्रत्ययः कथं समर्थनीयः इति प्रश्नः। अनेन प्रकारेण पीतः इति द्वयोः स्थलयोः विदितः इति एकस्मिन् स्थले कर्तरिक्तप्रत्ययः प्रयुक्तः दृश्यते। अत्र स्थितस्य गतिः चिन्तनीया इत्युक्ते पण्डितैः कविभिः यः प्रयोगः कृतः तस्य यथाशक्यं कथञ्चित् साधुत्वं प्रतिपादनीयम् इति कश्चन न्यायः वर्तते, इति कश्चन विषयः, इति किञ्चन मतं चिन्तनं वर्तते। अतः अनेनैव न्यायेन स्थितस्य गतिः चिन्तनीया इति मनसि स्वीकृत्य कथञ्चित् अत्र विद्यमानस्य विदितशब्दस्य पूर्वं विद्यमानस्य पीतशब्दस्य साधुत्वं ज्ञापनीयमेव इति वैयाकरणानां चिन्तनम्। केवलं वैयाकरणानां न, अपि तु काव्येषु काव्यानां विषये व्याख्यानं यैः लिखितं तैः अपि तादृशस्य साधुत्वनिर्णयस्य यत्नः कृतः अस्ति। अत्र किरातार्जुनीयस्य व्याख्याता मल्लिनाथः तस्य घण्टापथः इत्यस्मिन् व्याख्याने किरातार्जुनीयस्य मल्लिनाथविरचितं घण्टापथः इति व्याख्यानम् अस्मिन् व्याख्याने अस्यैव श्लोकस्य समर्थनार्थम् इत्युक्ते अस्मिन् श्लोके विद्यमानस्य विदित इति शब्दस्य साधुत्वार्थं बहून् उपायान् बहून् प्रकारान् सूचयति। तत्र अग्रिम स्लाइड् मध्ये सम्पूर्णं तत्र व्याख्यानं तस्य श्लोकस्य मया अत्र उपस्थापितमस्ति। एतत् सर्वं व्याख्यानं युष्माकम् अध्ययनार्थम् अस्ति। Line by line you are expected to study this entire व्याख्यान. I will walk you through it. परन्तु तत्र अस्मिन् व्याख्याने मुख्यरूपेण चत्वारः बिन्दवः
चत्वारि समाधानानि अस्य विदितशब्दस्य विषये उक्तानि सन्ति। एतानि एव समाधानानि तत्र पीतशब्दस्य विषये अपि भवितुम् अर्हन्ति। परन्तु इदानीं विदितशब्दं स्वीकृत्य एतानि समाधानानि पश्यामः, तस्मिन्नेव समये पीत इति शब्दस्य विषये अपि तेषां चिन्तनं कुर्मः। तर्हि अत्र अस्मिन् व्याख्याने आहत्य चत्वारि समाधानानि पाठितानि वर्तन्ते। अर्ष आदिभ्यः अच् इत्यनेन अच् प्रत्ययः वक्तव्यः इति प्रथमं समाधानम्। अथवा कर्तरि कर्मधर्मोपचारात् विदितवृत्तान्तः विदितः इति द्वितीयं समाधानम्। अथवा उत्तरपदलोपः अत्र द्रष्टव्यः इति तृतीयं समाधानम्। अथवा विदितः इस् विदितवान् सकर्मकाद् अविवक्षिते कर्मणि कर्तरिक्तः वक्तव्यः इति चतुर्थं समाधानम्। अनेन प्रकारेण अत्र आहत्य अस्मिन् व्याख्याने विदितः इति शब्दस्य तदनुषङ्गेन च पीतः इति शब्दस्य अपि अत्रापि पीत इत्यस्य विषये अपि अत्र चिन्तनं कृतमस्ति। अतः पीत इति शब्दस्य विषये अपि आहत्य चत्वारि समाधानानि उक्तानि सन्ति। एतेषाम् इदानीं क्रमेण अध्ययनं कुर्मः। एतत् सर्वं भवताम् अध्ययनार्थं भवतां पुस्तके वर्तते। तत्र प्रथमं समाधानम् अर्ष आदिभ्यः अच् इति तत्र व्याख्याने लिखितमस्ति। कः अर्थः? अत्र वत्सस्य विशेषणरूपेण प्रयुक्तः पीतः इति शब्दः कृदन्तः नास्ति एव, अपि तु तद्धितान्तः अस्ति इति प्रथमं समाधानम्। तत् कथमिति चेत् तत्र सोपानद्वयं विद्यते। आदौ पीतम् इत्यत्र भावेक्त प्रत्ययः क्रियते। यथा हसितं जल्पितम् एवमेव पीतम् इत्यत्र भावेक्त प्रत्ययः भवति पानम् इति अर्थः। यथा हसितम् इत्यस्य हसनम् इत्येव अर्थः, शयितम् इत्यस्य शयनम् इत्येव अर्थः, तथैव पीतम् इत्यस्य पानम् इत्येव अर्थः। तत्र तु पीत इति कृदन्तः शब्दः। तदुपरि द्वितीये सोपाने पीतम् अस्य अस्ति, the entity which is doing the action of drinking, पीतम् अस्य अस्ति इत्यस्मिन् अर्थे अस्य अस्ति इति सन्दर्भे तद्धितप्रकरणे विद्यमानः अच् इति कश्चन प्रत्ययः तत्र विधीयते। तत्र अर्ष आदिभ्यः अच् इति सूत्रम् अस्ति। सूत्रार्थः अत्र मया दत्तः अस्ति। अस्य अस्ति, something belongs to something, अस्य अस्ति इत्यस्मिन् अर्थे अर्ष आदिगणः, शब्दानां कश्चन गणः अस्ति अर्ष आदिगणः इति तस्य नाम। अर्ष आदिगणः अयं गणः अस्य गणस्य शब्दानां विषये अस्य अस्ति इत्यस्मिन् अर्थे अच् इति प्रत्ययः भवति। फॉर एग्जाम्पल, यथा अर्षः पाइल्स अस्य अस्ति, सः अर्षसः, अर्षस् प्लस अच्। उरः अस्य अस्ति, उरसः। तुन्दः तुन्दम् अस्य अस्ति, सः तुन्दः। अनेन प्रकारेण अस्मिन् गणे विद्यमानेभ्यः शब्देभ्यः अस्य अस्ति इत्यस्मिन् अर्थे अच् प्रत्ययः भवति। अयम् आकृतिगणः, अतः शिष्टप्रयोगमनुसृत्य अस्मिन् गणे अन्येऽपि शब्दाः भवितुम् अर्हन्ति। एतद् एव स्वीकृत्य अत्र अर्ष आदिभ्यः अच् इति सूत्रेण अर्ष आदिगणे पीत इति शब्दस्य स्थापनां कृत्वा पीतम् अस्य अस्ति, नो चेत् पानक्रियां करोति, पानक्रिया अस्य अस्ति
इत्यस्मिन् सन्दर्भे तद्धितान्तः पीतः इति शब्दः वत्सः इत्यस्य समानार्थरूपेण इत्यस्मिन् अर्थे सिद्ध्यति। पीतम् अस्य अस्ति इत्युक्ते सः येन पानं कृतं, यः पानं करोति सः वत्सः। अतः पीतं नो चेत् पानम् अस्याः अस्ति, अस्य अस्ति इति पीतः। पीतवान् इत्यर्थः। अर्ष आदिभ्यः अच इति अच प्रत्ययः। पीताः गावः, भुक्ताः ब्राह्मणाः इति महाभाष्ये दर्शनात्। महाभाष्ये अपि एतादृशः सन्दर्भः लभ्यते। पीताः गावः, cows who have drunk, भुक्ताः ब्राह्मणाः, ब्राह्मणाः यैः भोजनं कृतम्। अनेके एतादृशाः प्रयोगाः भाष्ये वर्तन्ते। एतदेव सर्वं रघुवंशस्य तस्मिन् श्लोके मल्लिनाथेन उक्तमस्ति। तत्र भाष्यस्य सन्दर्भः अपि मया अत्र दीयते। कर्तरीकृत इत्यस्मिन् सूत्रे भाष्यकारः अपि एनम् एव बिन्दुं स्पष्टीकरोति। अकारः मत्वर्थीयः। मत्वर्थीय इत्युक्ते अस्य अस्ति इति यः अर्थः अस्ति तस्यैव मत्वर्थः इति नाम्ना निर्देशः क्रियते। अतः अकारः मत्वर्थीयः। विभक्तम् एषाम् अस्ति इति विभक्ताः, पीतम् एषाम् अस्ति इति पीताः। अनेन प्रकारेण अत्र महाभाष्ये अपि अस्यैव विषयस्य समर्थनं कृतम् अस्ति। एतादृशम् अत्र अस्मिन् व्याख्याने इत्युक्ते विदितः इति शब्दस्य व्याख्याने विद्यमानं प्रथमं समाधानम् अर्ष आदिभ्यः अच इति अच् प्रत्ययः इति प्रथमं समाधानम्। तस्य स्पष्टीकरणं किञ्चित् अनन्तरमस्ति। अकारः अत्र मुद्रणदोषः अस्ति पुस्तके। अकारः मत्वर्थीयः, विभक्तम् एषाम् अस्ति इति विभक्ताः, पीतम् एषाम् अस्ति इति पीताः इति इदानीं मया कर्तरीकृत इत्यस्मात् सूत्रात् दर्शितम्। एतत् सर्वम् अत्र अर्ष आदिभ्यः अच इति अच् प्रत्ययस्य विषये अस्माभिः ज्ञेयम्। एतत् प्रथमं समाधानम्। अग्रे द्वितीयं समाधानं किमुच्यते? अथवा कर्तरि कर्मधर्मोपचारात् विदितवृत्तान्तः विदितः। कः अर्थः? तत्र द्वितीयं समाधानं कर्तरि कर्मधर्मोपचारः मन्तव्यः इति अस्ति। इत्युक्ते कर्मपदस्य अनुपस्थितौ, यत्र कर्मपदं न विद्यते तत्र कर्मपदस्य अनुपस्थितौ कर्मपदस्य धर्मम् इत्युक्ते कर्मत्वं कर्तरि आरोप्यते। कर्मपदस्य धर्मः कर्तरि आरोप्यते। तादृशं धर्मं कर्तरि आरोप्य कर्मपदस्य विशेषणरूपेण यः शब्दः तत्र अस्माभिः प्रयोक्तव्यः सः इदानीं कर्तुः विशेषणरूपेण प्रयुज्यते। एकवारं कर्मपदस्य धर्मः कर्तरि आरोप्यते चेत् कर्मपदसदृशमेव कर्तृपदेन सह व्यवहारः करणीयः इति अत्र आशयः। You treat the kartrupada as if it has qualities of karmapada in it. Now this is all hypothetical. एतादृशम् अन्यत् प्रायेण कुत्रापि न भवति, परन्तु स्थितस्य गतिः चिन्तनीया, कथञ्चित् समाधानं करणीयम् इति चिन्तनेन इति हेतुना इति मनसि निधाय तत्र व्याख्याने अयं बिन्दुः स्थापितः वर्तते। अतः कर्मणः यः गुणः कर्मत्वम् इति तस्य कर्तरि आरोपणम् अध्याहारः अतिदेशः क्रियते चेत् कर्मपदस्य विशेषणरूपेण प्रयुक्तः पीतः नो चेत् विदितः इति शब्दः इदानीं कर्तुः विशेषणरूपेण प्रयुज्यते। अतः पीतः इति शब्दः इदानीं वत्सः इत्यनेन सह प्रयुज्यते इति अत्र द्वितीयं समाधानं। पुनरेकवारं तत्र पश्यामः। कर्तरि कर्मधर्मोपचारात् विदितवृत्तान्तः विदितः इत्यत्र कर्तरि कर्मपदस्य धर्माणाम् आरोपणं भवति। अयमेव बिन्दुः
तत्र किरातार्जुनीयस्य प्रथमे श्लोके दर्शितः अस्ति। तृतीयं समाधानं, लेट्स् गो बैक टू द ओरिजिनल स्लाइड। तत्र तृतीयं समाधानम् अथवा उत्तरपदलोपः अत्र द्रष्टव्यः। पीतः इत्यत्र पीतोदकः इति किञ्चन उत्तरपदं वर्तते। पीतम् उदकं येन सह पीतोदकः वत्सः, नो चेत् पीतम् उदकं यया सा पीतोदका गौः। अनेन प्रकारेण तत्र किञ्चित् उत्तरपदं विद्यते, तस्य उत्तरपदस्य प्रक्रियायां कथञ्चित् लोपः भवति। अयमेव बिन्दुः तत्र व्याख्याने अग्रे स्पष्टीकृतः अस्ति। उत्तरपदलोपः अत्र द्रष्टव्यः। विभक्तधनाः विभक्ताः। विभक्त इति शब्दस्य कर्तरिप्रयोगः क्रियते चेत् विभक्तधनः इति किञ्चन उत्तरपदम् आसीत्, तस्य लोपः अभवत्। पीतोदकाः, उदकम् इति किञ्चन उत्तरपदमासीत्, तस्य लोपः अभवत्। अनेन प्रकारेण उत्तरपदस्य लोपं कृत्वा पीतः इत्येव शब्दः इदानीं वत्सस्य विशेषणरूपेण प्रयुज्यते। पीतोदकः वत्सः इति मूलरूपम्। उदक इति शब्दस्य कथञ्चित् बहुलं लोपः क्रियते। पीतः वत्सः नो चेत् पीता गौः इति तत्र सिद्ध्यति। अत्र अग्रे अस्मिन् व्याख्याने उच्यते, अत्र लोपशब्दार्थम् आह कैयटः। अत्र उत्तरपदलोपः इत्यत्र विद्यमानस्य लोपशब्दस्य विषये कैयटेन किमुक्तं? गम्यार्थस्य अप्रयोगः एव लोपः। तत्र विशिष्टं सूत्रं नास्ति, केन सूत्रेण लोपः भवति इति तस्य न उत्तरं, परन्तु गम्यार्थस्य यः अर्थः तत्र अस्माभिः ज्ञायते, वक्तव्यः, तादृशस्य अर्थस्य अप्रयोगः, नो चेत् तादृशस्य अर्थस्य निर्देशकः यः शब्दः तस्य अप्रयोगः इति एव अत्र लोपशब्दस्य अर्थः इति एव अत्र कैयटेन स्पष्टीक्रियते। गम्यार्थस्य अप्रयोगः एव लोपः इति अभिमतः। विभक्ताः भ्रातरः, अग्रिमं वाक्यं, विभक्ताः भ्रातरः इत्यत्र धनस्य विभक्तत्वं भ्रातृषु उपचारितम्। धनस्य वस्तुतः विभक्तधनाः भ्रातरः इति भवेत्, परन्तु धनः इति शब्दस्य तत्र लोपः कृतः। लोपे कृते तस्य यद् विभक्तत्वं तत् विभक्तशब्देनैव भ्रातृषु उपचारितं, पुनः तत्र धनः इति शब्दस्य प्रयोगः न दृश्यते इति। अनेनैव पीतोदक अनेनैव प्रकारेण पीतोदकाः गावः इत्यत्र वस्तुतः उदकं पीतम्, परन्तु उदकशब्दस्य कथञ्चित् लोपः भवति। उदकस्य पीतत्वं गोषु नो चेत् वत्सेषु आरोप्यते इति अत्र आशयः। अनेन प्रकारेण उत्तरपदस्य कथञ्चित् लोपं कृत्वा उत्तरपदस्य यः अर्थः सः एव पूर्वपदे आरोप्यते, नो चेत् सः एव विशेष्ये आरोप्यते। अतः पीतम् उदकं पीतोदकः इत्यस्य स्थाने पीतः इति प्रयोगः भवति। तत्र स्क्रीन्शाट् मध्ये अपि तदेव सर्वम् उक्तमस्ति, मया इदानीं स्पष्टीकृतं। पुनरेकवारं झटिति पश्यामः। अत्र लोपशब्दार्थम् आह कैयटः, गम्यार्थस्य अप्रयोगः एव लोपः अभिमतः। विभक्ताः भ्रातरः इत्यत्र धनस्य यद् विभक्तत्वं तद् भ्रातृषु उपचारितं। पीतोदकः गावः इत्यत्र अपि उदकस्य पीतत्वं गोषु आरोप्यते। तदेव अत्र अस्मिन् श्लोके वनेचरः विदितः इत्यत्रापि एतादृशम् उत्तरपदलोपं स्वीकृत्य स्पष्टीकरणं दातुं शक्यते। अग्रे अस्माभिः पूर्वं दृष्टौ द्वौ श्लोकौ नो चेत् उदाहरणद्वयम् अत्र लिखितमस्ति। पीतप्रतिबद्धवत्साम् इति आदौ अस्माभिः दृष्टम्। पातुं न प्रथमं व्यवस्यति जलं युष्मास्वपीतेषु या इति द्वितीयमुदाहरणम्। एतयोः द्वयोः अपि उदाहरणयोः कर्तरि पीतः शब्दः
अनेनैव प्रकारेण उत्तरपदलोपेन अस्माभिः स्पष्टीकर्तुं शक्यते इति अत्र सर्वं विवृतम् अस्ति। तत्र चतुर्थः कश्चन उपायः, चतुर्थः कश्चन विषयः, अथवा विदितः इस् इक्वल् टु विदितवान्, विदितः इत्येव विदितवान् इति सकर्मकाद् अपि अविवक्षिते कर्मणि कर्तरिक्तः। अयं चतुर्थः बिन्दुः सकर्मकधातोः कर्मणः अविवक्षायाम् अकर्मकत्वं स्वीक्रियते। मूलरूपेण तु धातुः सकर्मकः अस्ति, परन्तु यत्र कर्मपदस्य विवक्षा नास्ति, कर्मपदस्य विषये चिन्तनं सम्पूर्णरूपेण अनावश्यकम्, तत्र कर्मपदं नास्ति एव इति विचिन्त्य सकर्मकधातोः अपि अकर्मकधातुस्वरूपेण ग्रहणं शक्यम्। अतः अत्र पाधातोः कर्मपदस्य अनुपस्थितौ नो चेत् विद धातोः कर्मपदस्य अनुपस्थितौ उभयोः अपि अकर्मकत्वं स्वीकृत्य पीतः विदितः इत्यत्र गत्यर्थाकर्मक इति सूत्रेण कर्तरिक्तप्रत्ययः भवितुम् अर्हति इति अत्र चतुर्थः उपायः, चतुर्थः बिन्दुः। अतः अत्र मल्लिनाथः स्पष्टीकरोति सकर्मकाद् अपि अविवक्षिते कर्मणि, यत्र कर्मणः विवक्षा नास्ति, कर्मपदस्य विवक्षा नास्ति, तत्र अविवक्षिते कर्मणि कर्तरि क्तः, कर्तरीक्त प्रत्ययः। अयमेव विषयः भिन्नेषु व्याख्यानेषु, न केवलं मल्लिनाथेन, व्याकरणग्रन्थेषु अपि अयमेव विषयः बहुत्र उक्तः वर्तते। अत्र अकर्मकग्रहणेन अविवक्षितकर्मकाः अपि गृह्यन्ते इत्यत्र लक् कर्मणि च भावे च अकर्मकेभ्यः इत्यस्मिन् सूत्रे बालमनोरमायां स्पष्टीकृतमस्ति। लक् कर्मणि च भावे च अकर्मकेभ्यः, तस्मिन् सूत्रे विद्यमानः अकर्मकः इति शब्दः केवलम् अकर्मकधातूनामेव निर्देशं करोति इति न, अपि तु अविवक्षितकर्मकाणां, मूलरूपेण सकर्मकः धातुः परन्तु इदानीं कर्मपदस्य विवक्षा नास्ति, एतादृशानाम् अपि अत्र निर्देशः अवश्यं भवति इति आशयः। अग्रे समोगं मृच्छि पृच्छि स्वरत्यर्तिश्रुविधिभ्यः इत्यस्मिन् सूत्रे पदमञ्जिर्याम् अपि एका कारिका, एकः श्लोकः वर्तते। भाषापाकः प्रथमः इत्यस्मिन् पुस्तके अस्य अध्ययनं प्रायेण बहुभिः छात्रैः कृतं स्यात्। धातोः अर्थान्तरे वृत्तेर्धात्वर्थेनोपसङ्ग्रहात् प्रसिद्धेः अविवक्षातः कर्मणः अकर्मिका क्रिया। प्रसिद्धेः अविवक्षातः, यत्र कर्मपदस्य विवक्षा नास्ति तत्र अपि सकर्मकः धातुः अकर्मकरूपेण गृह्यते इति आशयः। काशिकायाम् अपि आशितः कर्ता, षष्ठाध्याये प्रथमपादे इदं सूत्रं विद्यते। आशितः कर्ता इत्यस्मिन् सूत्रे काशिकायाम् अपि कर्तरिक्त, अत्र आशितः इत्यत्र कर्तरिक्त कथं स्पष्टीकृतः अस्ति, तस्य साधुत्वं कथं ज्ञापितमस्ति इति चेत् आशेः अयम् आङ्पूर्वात् अविवक्षिते कर्मणि कर्तरिक्तः। आश इति धातोः आङ्पूर्वात् अविवक्षिते कर्मणि अत्र कर्तरीक्त प्रत्ययः भवति इति अत्र आशयः। अनेन प्रकारेण मल्लिनाथस्य अस्मिन् व्याख्याने चतुर्भिः प्रकारैः पीतः नो चेत् विदितः एतयोः शब्दयोः कर्तरिक्तप्रत्ययान्तप्रयोगः कथञ्चित् स्पष्टीकृतः वर्तते। किञ्च अग्रे युष्माकं पुस्तके एतान् चतुरः बिन्दून् विहाय कश्चन अन्यः पञ्चमः बिन्दुः अपि, पञ्चमं स्पष्टीकरणम् अपि तत्र उपस्थापितं वर्तते। तत्र बृघटवृत्तौ
तयोरेव कृत्यक्तखलर्थाः इत्यस्मिन् सूत्रे किञ्चित् अन्यत् पञ्चमं स्पष्टीकरणं तत्र दीयते। आदौ तु तेन अन्यानि स्पष्टीकरणानि उक्तानि सन्ति, विवक्षितत्वात् अकर्मकत्वे कर्तरिक्त इत्यादयः। तत्र वनाय पीत प्रतिबद्ध वत्साम् इति उदाहरणमपि तत्र दत्तमस्ति। अन्ते सः किं वदति, पीत प्रतिबद्धा इत्यत्र पिबतीः वा अन्तर्भावितण्यर्थः इत्युक्ते णिच् प्रत्ययः अस्ति, तस्य प्रयोगः न करणीयः, परन्तु तत्र स्वार्थे एव प्रेरणार्थकं रूपं प्रयुक्तम् अस्ति इति तत्र आशयः, इति तत्र अर्थः ग्रहीतव्यः। णिच् प्रत्ययं विना णिच् प्रत्ययस्य रूपं प्रयुक्तम् अस्ति इति स्वीकर्तव्यम्। इत्युक्ते पायितः इत्युक्ते निजन्तः इत्यस्मिन्नेव अर्थे पीतः इति शब्दः प्रयुज्यते। अनेन प्रकारेण अत्र पञ्चभिः प्रकारैः पीतः नो चेत् विदितः इत्यस्य समाधानम् उक्तमस्ति। अत्र महान् विषयः, अथ संक्षेपेण पुनः वदामि। स्थितस्य गतिः चिन्तनीया इति न्यायेन पीतः विदितः इत्यादिषु स्थलेषु यः कर्तरिक्तप्रत्ययः प्रयुक्तः श्रूयते, दृश्यते, भासते, तस्य पञ्चभिः प्रकारैः समाधानं युष्माकं पुस्तके उक्तमस्ति। अच् प्रत्ययान्तः तद्धितान्तः पीतशब्दः, नो चेत् कर्तरि कर्मधर्मोपचारः मन्तव्यः, नो चेत् उत्तरपदलोपः स्वीकर्तव्यः, नो चेत् कर्मणः अविवक्षायां सकर्मकधातोः अपि अकर्मकत्वं स्वीक्रियते, नो चेत् अन्तर्भावितण्यर्थे मूलधातौ एव णिच् प्रत्ययस्य अर्थः अस्ति। अनेन प्रकारेण अन्तर्भावितण्यर्थे अत्र पीत इत्यस्य पायित इत्यस्मिन् अर्थे प्रयोगः क्रियते इति आशयः। अनेन प्रकारेण अस्मिन् पाठे पीतः विदितः एतादृशयोः शब्दयोः, एतादृशानाम् अन्येषाम् अपि शब्दानां स्थितस्य गतिः चिन्तनीया। Whatever has been employed should be justified. This does not give you a license of using these prayogas like this. केवलं शिष्टैः कविभिः मान्यैः अयं प्रयोगः कृतः, अतः कथञ्चित् तस्य साधुत्वं ज्ञापनीयम्। युष्माभिः एतादृशः प्रयोगाः न करणीयाः, परन्तु तस्य कृतानां प्रयोगानां साधुत्वं कथं ज्ञापनीयम् इति चेत् तत्र पञ्च प्रकाराः, पञ्च पद्धतयः वर्णिताः वर्तन्ते। अत्रैव भवतां पुस्तके विद्यमानस्य 200-अधिकशततमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 22-अधिकशततमः पाठः मूषकः, मोषकः, मूषिकः, मूषः इति भिन्नानां शब्दानां, सदृशानां शब्दानां, समानार्थकानां शब्दानां साधुत्वं प्रतिपादयति। तत्र आदौ मूषकः इति शब्दः, मूषक इत्यत्र मूष दीर्घ उकारः अस्ति। मूषस्तेये इति भ्वादिगणस्य धातुः मूषस्तेये इत्यस्मात् धातोः कर्तरि णवुल् प्रत्ययः, टैपो, णवुल् तृचौ इति सूत्रेण णवुल् इति प्रत्ययः भवति। यथा लिख इत्यस्य लेखकः, पठ इत्यस्य पाठकः, कृ इत्यस्य कारकः, क्रियायाः कर्ता निर्दिश्यते। अनेनैव प्रकारेण मूष इति धातोः कर्तरि णवुल् प्रत्यये कृते मूषक इति शब्दः सिद्ध्यति। मूषति चोरयति सः मूषकः,
सामान्यरूपेण मूषकः इति शब्दः अनेनैव प्रकारेण सिद्ध्यति। अनन्तरं सः राट् मौस् इत्यस्मिन् अर्थे प्रयुज्यते, आखुः इत्यस्मिन् अर्थे प्रयुज्यते। परन्तु मूषकः इत्युक्ते चोरयति इति सामान्यः अर्थः। तत्र प्रक्रियायाम् अङ्गस्य गुरूपधत्वात्, अत्र दीर्घः उकारः अस्ति, अङ्गस्य गुरूपधत्वात् पुगन्तलघुपदस्य च इत्यस्य प्रसक्तिः नास्ति, अतः उपधागुणः अपि न प्रवर्तते। अनेन प्रकारेण मूषक इति शब्दस्य एका व्युत्पत्तिः दत्ता अस्ति। तत्र अमरकोशस्य सुधाव्याख्याने मूषकः वज्रदशनः, somebody with a strong bite, मूषकः वज्रदशनः क्रमः काण्डः बिलेशयः, बिलेशेते, sleeps or stays in a small hole, बिलेशयः इत्येतानि सर्वाणि भिन्नानि समानार्थकानि पदानि अपि उक्तानि सन्ति। अस्यैव शब्दस्य अन्यैः भिन्नैः प्रकारैः अपि व्युत्पत्तिः युष्माकं पुस्तके दत्ता वर्तते। मुष, पुनरेकवारम् उपधादीर्घः एव, मूष इति धातुः, तस्मात् धातोः इगुपधज्ञाप्रीकिरक्कः इति सूत्रेण कर्तरि क इति प्रत्ययः भवति। यथा णवुल् इति प्रत्ययः तथैव क इति प्रत्ययः भवति। इगुपधज्ञा प्रीकिर इति सूत्रेण कर्तरि क इति प्रत्ययः भवति। अस्मिन् क प्रत्यये ककारः इत्संज्ञकः, तस्य लोपः भवति। मूष प्लस् अ, मूष इति शब्दः सिद्ध्यति। तत्र स्वार्थे तद्धितसंज्ञकः कन् प्रत्ययः मूषक इति शब्दः सिद्ध्यति। पुनरेकवारम् अर्थे भेदः नास्ति, सः एव अर्थः, परन्तु अत्र किञ्चित् पृथग् रूपेण व्युत्पत्तिः दीयते। पूर्वस्मिन् बिन्दौ तु णवुल् प्रत्यये कृते मूषकशब्दः, इदानीम् आदौ क प्रत्ययः, तदनन्तरं स्वार्थे कन्, तद्धितसंज्ञकः कन् प्रत्ययः, अनेन मूषक इति शब्दः सिद्ध्यति। तृतीया अपि काचित् व्युत्पत्तिः तत्र दत्ता वर्तते। मूष इति धातोः क्वुन् इति कश्चन उणादिप्रत्ययः उक्तः अस्ति। अत्र स्क्रीन् मध्ये दृश्यते क्वुन् शिल्पि संज्ञयोरपूर्वस्यापि इति सूत्रेण क्वुन् इति कश्चन प्रत्ययः विधीयते। शुनक, भषक, चरक, चषक, रजक इति भिन्नानि उदाहरणानि मूषक इति अपि अनेनैव सूत्रेण सिद्ध्यति इति तत्त्वबोधिन्यां कृदन्तरूपमालायां च वर्णनं कृतमस्ति। अनेन प्रकारेण मूषक इति शब्दस्य त्रिभिः प्रकारैः व्युत्पत्तिः दीयते। आदौ णवुल् तृचौ इति सूत्रेण णवुल् प्रत्ययान्तः मूषकशब्दः, नो चेत् इगुपधज्ञा प्रीकिरक्कः इत्यनेन क प्रत्ययान्तः मूषशब्दः, तस्माद् स्वार्थे कन् मूषक, नो चेत् औणादिकः क्वुन् प्रत्ययः तत्र संस्थाप्यते चेत् मूष प्लस् क्वुन् इत्यत्र वु इत्यस्य अक आदेशः मूषक इति शब्दः सिद्ध्यति। अनेन प्रकारेण सिद्धः मूषक इति शब्दः स्त्रीलिङ्गे कथं प्रयुज्यते इति चेत् तत्र वस्तुतः स्त्रीप्रत्ययप्रकरणे जातेः अस्त्रीविषयादयोपधात् इति किञ्चन सूत्रं वर्तते। अस्य सूत्रस्य इदानीम् अध्ययनं नापेक्ष्यते, केवलं तत्र इदमेकं सूत्रमस्ति, एकवाक्येन अत्र सन्दर्भं वदामि। जातेः, जातिवाचकः यः शब्दः, येन शब्देन जातेः निर्देशः भवति, अ स्पीशीस्। यथा रैट् इति वदामश्चेत् सामान्यरूपेण मूषकजातिः, मूषक, कुक्कुर, नो चेत् गजः, व्याघ्रः इति सर्वं वदामश्चेत् तत्र जातिः अस्ति इति स्वीक्रियते। रामः इति वदामश्चेत् कश्चन एकः मनुष्यः, परन्तु मूषकः, नो चेत् कुक्कुरः, नो चेत् व्याघ्रः इति किञ्चित् वदामश्चेत् तत्र जातेः निर्देशः, अ स्पीसीस् has been indicated,
इति सामान्यरूपेण स्वीक्रियते। अस्य शब्दस्य विषये स्त्रीत्वे विवक्षिते स्त्रीत्वं द्योतयितुं नीष् इति कश्चन प्रत्ययः भवति। अतः मूषकशब्दस्य विषये अपि जातिनिर्देशत्वात् नीष् इति प्रत्ययः भवेत्। परन्तु अजाद्यतष्टाप् इति सूत्रे विद्यमानः अजादिगणः अस्मिन् गणे मूषिका इति शब्दः विशेषरूपेण पाठितः वर्तते। अजाद्यतष्टाप् इति सूत्रेण टाप् इति प्रत्ययः भवति। पूर्वं तु अस्माभिः ङीष् इति दृष्टः, तद् बाधित्वा अजाद्यतष्टाप् इति सूत्रेण अजादि इति कश्चन गणः, अजादि doesn't mean the one that begins with a swara, अजादि इति कश्चन गणः, अजा इति तस्य प्रथमः शब्दः, अतः अजादि इति उच्यते। अजादिगणे ये शब्दाः विद्यन्ते तेषां विषये टाप् इत्येव साधु इति आशयः। अजादिगणे एडका, कोकिला, अजा, चटका, अश्वा, तदनन्तरं मूषिका इति अस्ति। अतः मूषकशब्दस्य विषये जातेः इति सूत्रेण प्राप्तं ङीष् प्रत्ययं बाधित्वा अजाद्यतष्टाप् इति सूत्रेण टाप् प्रत्ययः एव भवति। मूषक प्लस टाप् इत्यत्र प्रक्रियायां प्रत्ययस्थात् कात् पूर्वस्यात् इदाप्यसुपः इति सूत्रेण सूत्रस्य अध्ययनं नावश्यकं, केवलं सूत्रं स्मरणे स्थापनीयम् इति सूत्रेण इकारादेशः भवति। अतः मूषिका इति भवति। मूषक प्लस टाप् इत्यत्र ककारात् पूर्वम् इकारादेशः भवति। मूषिका इति अत्र रूपं सिद्ध्यति। अनेन प्रकारेण त्रिभिः प्रकारैः मूषक इति शब्दस्य सिद्धिम् उक्त्वा तदनन्तरं मूषिका इति शब्दस्य सिद्धिः अपि भवतां पुस्तके उक्ता वर्तते। तस्मिन्नेव लेखे केचन अन्ये अपि शब्दाः पाठिताः वर्तन्ते। मोषकः इति कश्चन शब्दः, मुष अत्र ह्रस्वः उकारः अस्ति। पूर्वं तु अस्माभिः दीर्घः उकारः दृष्टः मूष इति, तस्य स्थाने मुष इति क्रियादिगणस्य धातुः, नवमगणस्य धातुः मुष्णाति इति रूपं भवति। पूर्वं तु अस्माभिः स्तेये इति भ्वादिगणस्य धातुः दृष्टः, इदानीं मुष स्तेये अर्थः सः एव, परन्तु क्रियादिगणस्य धातुः मुष्णाति चोरयति इत्यर्थः। तत्र अणुवुल् प्रत्यये कृते उगन्तलघुपदस्य चेत् उपधागुणः मोषक इति शब्दः सिद्ध्यति। अत्र अजाद्यतष्टाप् इति टाप् प्रत्ययः पुनः क्रियते, मोषिका इति अत्र रूपं सिद्ध्यति, स्त्रीत्वे विवक्षिते। अनेन प्रकारेण मोषकः इत्यस्य अपि तत्र अग्रे सिद्धिः पाठिता वर्तते। मूषिकः इति कश्चन तृतीयः शब्दः, तस्यापि सिद्धिः पुस्तके दत्ता अस्ति। मुषस्तेये, पुनरेकवारं ह्रस्वः एव उकारः तत्र, मुषस्तेये इत्यस्मात् धातोः किकन् इति कश्चन उणादिप्रत्ययः पाठ्यते। मुषेः दीर्घश्च इति सूत्रेण किकन् इति प्रत्ययः मुष इति ह्रस्व घटितात् धातोः, मुष प्लस किकन्, तत्र प्रक्रियायां दीर्घादेशः अपि भवति। अतः मुषेः दीर्घश्च, दिस शुड बी ह्रस्व, टाइपिंग मिस्टेक, अत्र पश्यामः मुषेः, अत्र पश्यामः मुषेः दीर्घश्च इति अस्ति, ह्रस्व उकारः अस्ति। अतः मुषेः दीर्घश्च इति सूत्रेण मुष इति ह्रस्वघटितात् धातोः किकन् इति प्रत्यये कृते अस्मिन् सूत्रे दीर्घविधिः उक्तः अस्ति, अतः दीर्घविधिः अपि क्रियते। तत्र मूषिक इति दीर्घघटितं रूपं सिद्ध्यति। मुष्णाति द्रव्याणि, दिस शुड बी ह्रस्व, मुष्णाति द्रव्याणि इति मूषिकः इति अत्र आशयः। अमरकोशे अपि अयं शब्दः मूषिकः इति विद्यते। उन्दुरुः, मूषिकः, आखुः
इति समानार्थकाः शब्दाः इति आशयः। इदानीं पश्यामः, अत्र मुष इति ह्रस्वघटितात् धातोः किकन् इति प्रत्यये कृते सूत्रेण दीर्घादेशे कृते मूषिक इति शब्दः सिद्ध्यति। परन्तु पूर्वम् अस्माभिः मूष इति दीर्घघटितः धातुः अपि दृष्टः। तस्मात् धातोः यदि किकन् प्रत्ययः क्रियते तर्हि दीर्घः इति पुनः विधानम् अपि नैव आवश्यकम्। केवलं मुष प्लस किकन् इत्यत्र मूषिक इति अवश्यं शब्दः सिद्ध्येत्। अतः दीर्घघटितात् धातोः एव किकन् प्रत्ययः भवेत् इति अत्र अस्माभिः वक्तुं शक्यते। अयमेव बिन्दुः अत्र कृदन्तरूपमालायाम् अपि उक्तः अस्ति। मूष इति दीर्घघटितः धातुः भ्वादिगणे अवश्यं विद्यते। अस्मात् धातोः किकन् प्रत्यये दीर्घवचनम् अन्तरेण, दीर्घवचनं विना अपि मूषिक शब्दः अवश्यं सिद्ध्यति। ह्रस्वघटितः धातुः अस्ति चेत् सूत्रे दीर्घविधानम् आवश्यकम्, यतः मूषिकः इति अन्तिमः शब्दः। परन्तु मूलरूपेणैव धातौ उकारः दीर्घ उकारः विद्यते चेत् तादृशं दीर्घवचनं नावश्यकम्। अतः दीर्घवचनम् अन्तरेणापि मूषिकशब्दस्य सिद्धिः भवति। अतः दीर्घवचनं स्पष्टार्थम् अस्मिन् सूत्रे दीर्घवचनं वस्तुतः अनावश्यकं स्पष्टार्थं किञ्च तत्र मुष इत्यस्य स्थाने मूष इत्येव वक्तव्यम्। एतादृशं स्पष्टीकरणं कृदन्तरूपमालायां विद्यते। एवं च मुषेहेण्वुलीमुषकः सः एव मूष धातुः यस्मात् णवुल् प्रत्यये कृते मुषकः एवमेव अत्रापि मूष तस्मादेव धातोः किकन् प्रत्यये कृते मुषिकः इति दशपादि उणादि पाठे किञ्चन विवरणं लभ्यते इति निर्देशः कृदन्तरूपमालायां वर्तते। अतः मूष इत्यस्मात् अपि किकन् प्रत्ययः भवति इति निर्णयः स्त्रीत्वे अजाद्यतष्टाप् इति टाप् प्रत्ययः मूषिका इति रूपं सिद्ध्यति। अत्र इकारः तु शब्दे एव अस्ति, मूषिक इत्यत्रैव इकारः अस्ति। अतः अत्र प्रत्ययस्थात् कात् इत्यनेन इत्वं न भवति, अत्र मूलरूपेणैव इकारः वर्तते। अनेन प्रकारेण युष्माकं पुस्तके अत्र मोषकः इति शब्दस्य मूषिकः इति शब्दस्य च सिद्धिः प्रदर्शिता वर्तते। तत्र अग्रे पाठितः कश्चन अन्यः शब्दः मूषः इति अस्ति। अयं मूषः इति शब्दः मूषस्तेये इत्यस्मात् धातोः नन्दिग्रहिपचादिभ्यो लिणिन्यचः इति सूत्रेण अच् प्रत्यये कृते सिद्ध्यति। मूष इति शब्दः सुधाटीकायुक्ते अमरकोशे तत्र व्याख्याने अपि निर्दिष्टः वर्तते। मूषति इति मूषः। अनेन प्रकारेण आहत्य चत्वारः शब्दाः मूषकः, मोषकः, मूषिकः, मूषः इति चत्वारः शब्दाः अत्र निर्दिष्टाः वर्तन्ते। मूष इति शब्दस्य विषये स्त्रीत्वे किञ्चित् विवरणं कृतमस्ति। मूष इत्यत्रापि जातेरस्त्री विषयादयोपदात् इत्यनेन ङीष् भवेत्, परन्तु मूष इति शब्दः अजादिगणे स्वीक्रियते, अतः तस्मात् टाप् प्रत्ययः भवति। मूष इति शब्दः गौरादिगणे अपि स्वीक्रियते, तस्मात् ङीष् इति प्रत्ययः अपि भवति। I will take a step back and explain all this gana business. तो तत्र स्त्री प्रत्यय प्रकरणे किम् अस्ति? भिन्नाः गणाः वर्तन्ते। अजादिगणः अस्ति चेत् अयं प्रत्ययः, गौरादिगणः अस्ति चेत् अयं प्रत्ययः, बौहादिगणः अस्ति चेत् अयं प्रत्ययः। अनेन प्रकारेण भिन्नाः गणाः कृताः सन्ति, भिन्नेभ्यः गणेभ्यः भिन्नाः प्रत्ययाः उक्ताः सन्ति। यदि कश्चन एकः शब्दः द्वयोः गणयोः बहुषु गणेषु वा विद्यते तर्हि तस्य तस्य गणस्य सः सः प्रत्ययः तत्र अवश्यं भवितुम् अर्हति।
अनेन प्रकारेण अयं मूषः इति शब्दः गौरादिगणे अपि अस्ति। गौरादिगणे ये शब्दाः सन्ति तेभ्यः ङीष् इति स्त्रीप्रत्ययः विधीयते। अयं शब्दः अजादिगणे अपि अस्ति। अजादिगणे ये शब्दाः सन्ति तेषां विषये टाप् इति भवति। अतः उभयत्र उपस्थितिः अस्ति, अतः टाप् अपि भवति ङीष् अपि भवति। अतः मूषा मूषी इति रूपद्वयम् अत्र वर्तते। वस्तुतः एतयोः द्वयोः अपि गणयोः आवल्याम् अयं शब्दः न विद्यते, तथापि कोशे एतयोः गणयोः अस्य निर्देशः कृतः अस्ति। शिष्टैः अपि एतत् स्वीक्रियते। द्वयोः अपि गणयोः आकृतिगणत्वं मत्वा तत्र अस्य शब्दस्य स्थापना कर्तुम् अवश्यं शक्यते। अनेन प्रकारेण अत्र मूषकः, मूषिकः, मोषकः, मूषः इति चत्वारः अपि शब्दाः रैट माउस इत्यस्मिन् अर्थे तेषां निष्पत्तिः, तेषां व्युत्पत्तिः दर्शिता वर्तते। अन्ते अस्मिन् लेखे एकः श्लोकः, सरलः श्लोकः उक्तः अस्ति। यथा आखुः माउस इत्यस्मिन् अर्थे एते शब्दाः प्रयुज्यन्ते, तथैव महाकृपणः अस्मिन् अर्थे अपि एते सर्वे शब्दाः भवितुम् अर्हन्ति इति तत्र निर्देशः विद्यते। अस्मिन् सन्दर्भे एकः सरलः श्लोकः अपि तत्र उक्तः अस्ति। विभवे सति नैवात्ति न ददाति जुहोति च। विभवम् अस्ति, सर्वं धनम् अस्ति, ऐश्वर्यम् अस्ति, तथापि न अत्ति, तस्य उपभोगं न स्वीकरोति। न ददाति, दानमपि न करोति। न जुहोति, त्यागम् अपि न करोति। एतादृशं विभवम् अस्ति चेदपि एतादृशं किमपि न करोति। Just has the money in the bank, does not use it, does not donate it, does not ignore it or apply it for right things or get rid of it, whatever. Tam akhuhu, ahuhu, tam ahuhu, akhum. That person is referred as akhu or mushaka iti artha. Tasya annam bhuktva. If you eat at such person's house, it's extremely hard for you to nullify that papa. Kruchena, कृच्छ्रेण दुःखेन कष्टेन शुध्यति। यः कोऽपि मनुष्यः कृपणस्य गृहं गत्वा तस्य अन्नं भुङ्क्ते सः कृच्छ्रेण शुध्यति इति अर्थः। विभवे सति नैवात्ति न ददाति जुहोति च तमाखुराहुं तस्यान्नं भुक्त्वा कृच्छ्रेण शुध्यति इति श्लोकः मार्कण्डेयपुराणे आचाराध्याये वर्तते। अयमेव श्लोकः अत्र अन्ते दत्तः अस्ति। अस्मिन्नेव श्लोके मूषकः इत्यस्य महाकृपणः इति अर्थः अपि स्पष्टीभवति। अत्र भवतां पुस्तके विद्यमानस्य 22अधिकशततमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः एकविंशत्यधिकशततमः पाठः णत्वप्रकरणस्य मुख्यान् नियमान् स्पष्टीकरोति। तत्र अस्माभिः ज्ञायते बालशब्दस्य बालेन बालानाम् इति रूपं भवति। रामशब्दस्य रामेण रामाणाम् इति णत्वं भवति। एतादृशं णत्वं तस्य अष्टाध्याय्यां बहवः उपचत्वारिंशाः नियमाः अराउण्ड् 40 रूल्स् सूत्रास् प्रोक्ताः वर्तन्ते। तत्र अष्टमाध्यायस्य चतुर्थपादस्य प्रारम्भः एव रसाभ्यां नोणः समानपदे अट्कुप्वाङ्व्यवायेपि इति सूत्रेण भवति, इति सूत्राभ्यां भवति। तत्र अनेन सूत्रेण णत्वप्रकरणस्य प्रारम्भः क्रियते। अस्मात् सूत्रात् आरभ्य 8439 क्षुभ्नादिषु च इति यावत्सु सर्वेषु अपि सूत्रेषु णत्वं पाठितं वर्तते। अस्मिन् प्रकरणे विद्यमानेभ्यः सूत्रेभ्यः
प्रायेण पञ्चसूत्राणि युष्माकं पुस्तके दत्तानि सन्ति, युष्माकम् अध्ययनार्थम् एतानि सन्ति, क्रमेण पश्यामः। तत्र प्रथमं सूत्रं रसाभ्यां नोणः समानपदे, द्वितीयं सूत्रम् अट्कुप्वाङ् व्यवायेपि तत्र वार्तिकं विद्यते, रुवर्णान्नस्य णत्वं वाच्यम्। I expect everybody to know this. If you don't know this, you seriously should not give Bhasha Paka exam. So this is very trivial. सो अत्र पदे विद्यमानेन रेफेण शकारेण रुवर्णेन तस्मिन्नेव पदे अव्यवहितरूपेण विद्यमानस्य नकारस्य नो चेत् अट् कु पु आङ् नुम् इत्येतेषां व्यवधानादनन्तरं विद्यमानस्य नकारस्य णकारादेशः भवति। चतुर्णां पुष्णाति रामेण पुष्पाणि पितॄणाम् इति भिन्नानि उदाहरणानि। तत्र अग्रिमं सूत्रं युष्माकम् अध्ययनार्थमस्ति पूर्वपदात् संज्ञायाम् अगः। यत्र संज्ञावाचकः कश्चन शब्दः अस्ति, शूर्पणखा इति उदाहरणं, रामायणम् इति अपरम् उदाहरणं, तत्र पूर्वपदे यद्यपि रेफः विद्यते तथापि तेन रेफेण उत्तरपदे विद्यमानस्य नकारस्य णत्वं भवति। पूर्वम् अस्माभिः यत्किमपि सूत्रद्वयं दृष्टं रसाभ्यां नोणसमानपदे अट्कुप्वाङ् व्यवायेपि तत्र एकस्य पदस्य एव चिन्तनम् अस्ति, समानपदे इति उक्तमस्ति। इदानीम् अग्रे गत्वा सर्वत्र 843 इत्यस्मात् आरभ्य सर्वत्र पदद्वयस्य विषये चिन्तनमस्ति। एकमेव पदमस्ति चेत् रसाभ्यां नोणसमानपदे इत्यनेनैव तत्र णत्वं सम्भवति, परन्तु पदद्वयम् अस्ति चेत् पूर्वपदे विद्यमानेन रेफेण शकारेण वा उत्तरपदे विद्यमानस्य नकारस्य णत्वं कथं भवति इत्यस्मिन् विषये भिन्नाः नियमाः, भिन्नानि सूत्राणि तत्र अग्रे उक्तानि सन्ति। तेषु इदम् अन्यतमं सूत्रं पूर्वपदात् संज्ञायामगः। संज्ञायाः विषये संज्ञायाः निर्देशार्थं पूर्वपदे शूर्प इत्यत्र रेफः विद्यते, पूर्वपदे विद्यमानेन रेफेण नो चेत् षकारेण उत्तरपदे नखा इत्यत्र विद्यमानस्य नकारस्य णत्वं भवति। शूर्पाः इव नखाः यस्याः इत्यत्र शूर्पणखा इति सिद्ध्यति। एवमेव रामायणं ग्रन्थस्य संज्ञा अस्ति, पूर्वपदे विद्यमानेन रेफेण उत्तरपदे विद्यमानस्य नकारस्य णत्वं भवति, रामायणम् इति शब्दः सिद्ध्यति। तत्र युष्माकमध्ययनार्थं तृतीयं सूत्रं वा भावकरणयोः इति। इदं सूत्रं पान इति शब्दस्य विषये एव अस्ति। पा पिबति इत्यस्मात् धातोः ल्युट् प्रत्यये कृते पान इति शब्दः सिद्ध्यति। अस्य शब्दस्य नकारस्य णत्वं कथं भवति अस्मिन् विषये इदं सूत्रं प्रवर्तते। तत्र ल्युट् प्रत्ययः कृत्संज्ञकः ल्युट् प्रत्ययः भिन्नेषु अर्थेषु भवति। भावार्थे ल्युट् प्रत्ययः भवति, यथा लेखनं करणं हसनं जल्पनं सर्वत्र भावार्थे ल्युट् प्रत्ययः अस्ति। कुत्रचित् करणे अपि ल्युट् प्रत्ययः भवति। लेखनी इत्यत्र ल्युट् प्रत्ययः करणे अस्ति, लिख्यते अनया, इन्स्ट्रुमेंट लिख्यते अनया सा लेखनी इति। एतादृशं भावार्थे यः पानशब्दः नो चेत् करणे यः पानशब्दः तस्य नकारस्य पूर्वपदस्थरेफेण पूर्वपदस्थ षकारेण वा विकल्पेन णत्वं भवति। उदाहरणं क्षीरपानं नो चेत् क्षीरपाणम्। क्षीरस्य पानं, ड्रिंकिंग ऑफ मिल्क, क्षीरस्य पानम् इत्यत्र क्षीर इति पूर्वपदं, पान इति उत्तरपदं, पान इति शब्दः भावे प्रयुक्तः अस्ति, अतः क्षीरस्य पानम् इत्यत्र रेफः विद्यते। षकारः अपि अस्ति परन्तु तस्मादनन्तरं रेफः अस्ति, रेफः विद्यते। तस्य रेफस्य उपस्थितौ पान इति शब्दे विद्यमानस्य नकारस्य विकल्पेन णत्वं भवति, क्षीरपाणं नो चेत् क्षीरपानम् इति शब्दद्वयं सिद्ध्यति। अनेनैव प्रकारेण करणे प्रयुक्तः पानशब्दः क्षीरं पीयते अनेन, करणे वृत्तिः अस्ति, क्षीरं पीयते अनेन
the object with which the milk is drank. क्षीरं पीयते अनेन सः क्षीरपाणः कंसः चषकः इति अर्थः क्षीरपाणः कंसः तत्रापि विकल्पेन णत्वं भवति क्षीरपानः क्षीरपाणः उभयथा साधुत्वम् अस्ति चतुर्थं सूत्रं पञ्चसूत्राणि सन्ति तेषु चतुर्थं सूत्रं प्रातिपदिकान्तनुं विभक्तिषु च इति किञ्चित् क्लिष्टमस्ति पश्यामः प्रातिपदिकान्तनुं विभक्तिषु च पूर्वपदे पुनरेकवारं पूर्वपदम् उत्तरपदं सर्वत्र वर्तते पूर्वपदे विद्यमानः यः रेफः पूर्वपदे विद्यमानः यः शकारः तेन उत्तरपदस्य त्रयाणां नकाराणां णत्वं भवति प्रातिपदिकान्त प्रातिपदिकस्य अन्ते विद्यमानः यः नकारः यथा माशवापिन् इति प्रातिपदिकमस्ति माशवापिन् अस्मिन् प्रातिपदिके अन्ते नकारः विद्यते अत्र पदद्वयं माश इति पूर्वपदं वापिन् इति उत्तरपदम् उत्तरपदस्य अन्ते नकारः विद्यते पूर्वपदे षकारः अस्ति पूर्वपदस्य षकारेण उत्तरपदस्य अन्ते विद्यमानस्य इत्युक्ते माशवापिन् इति प्रातिपदिकस्य अन्ते विद्यमानस्य नकारस्य विकल्पेन णत्वं भवति अतः माशवापिणौ माशवापिनौ इति उभयथा प्रयोगः भवति दट् इस् प्रातिपदिकान्त अस्मिन्नेव सूत्रे प्रयुक्तः द्वितीयः नियमः नुम् इति यत्र नुमागमः भवति यथा फलानि इत्यत्र नपुंसकस्य झलचः इति नुमागमः प्रवर्तते एवमेव व्रीहिवाप इति अकारान्त नपुंसकलिङ्गः शब्दः व्रीहिवाप इत्यस्मिन् शब्दे नपुंसकस्य झलचः इत्यनेन नुमागमः भवति आदौ जस् इति प्रत्ययः व्रीहिवाप प्लस् जस जस्सोः शिः इति शी तत्र शि सर्वनामस्थानम् इति सर्वनामस्थानसंज्ञा तदनन्तरं नपुंसकस्य झलचः इति नुमागमः अनेन प्रकारेण व्रीहिवाप प्लस् इ इत्यत्र नुमागमे कृते व्रीहिवापानि व्रीहिवापाणि इति रूपद्वयं भवति अत्रापि नुमागमस्य नकारस्य विकल्पेन णत्वं कृतं दृश्यते एतद् द्वितीयं नुम् इति तृतीयं तु विभक्तिषु च विभक्तिप्रत्ययस्य अन्ते तृतीया एकवचनस्य इन इति प्रत्ययः अस्ति टागसिकसामिनात्स्यः इत्यनेन इन इति आदेशः भवति अस्य इन इति प्रत्ययस्य यः नकारः सः विभक्तिप्रत्ययस्य नकारः अस्ति तस्य णत्वं भवति अतः माशवाप इति कश्चन शब्दः अकारान्तपुल्लिङ्गः शब्दः अस्य तृतीया एकवचनं माशवापेण नो चेत् माशवापेन इति भवति नपुंसकलिङ्गे अपि अस्य प्रयोगः भवति एतदेव रूपं माशवापेण माशवापेन अनेन प्रकारेण अत्र प्रातिपदिकान्त नुम् तथा विभक्तिप्रत्यये विद्यमानः यः नकारः तस्य पूर्वपदस्थ रेफेण शकारेण वा विकल्पेन णत्वं प्रवर्तते अन्तिमं सूत्रं सरलमस्ति अष्टमाध्यायस्य चतुर्थे पादे चतुर्दशम् इदं सूत्रम् उपसर्गाद् असमासेऽपि णोपदेशस्य धातुपाठे केचन धातवः ण इति उपदेशेन उक्ताः सन्ति मूलधातुः नम इति अस्ति परन्तु मूलरूपेण णम इति णकारेण सह तस्य निर्देशः क्रियते मी इति मूलधातुः अस्ति तस्य णीय इति णकारेण निर्देशः क्रियते नश इत्यस्य णश इति णकारेण निर्देशः औपदेशिकस्वरूपे क्रियते एतादृशः धातुः णोपदेशः उपदेशे णकारस्य निर्देशः अस्ति अतः णोपदेशः धातुः इति उच्यते णोपदेशे धातौ विद्यमानः यः प्रथमः नकारः यथा णम इत्यत्र परिवर्तनं कृत्वा नम इति भवति तस्य नकारः नी इत्यस्य नकारः नश इत्यस्य नकारः अनेन प्रकारेण णोपदेशधातोः आदौ विद्यमानः यः नकारः तस्य
रेफयुक्तस्य उपसर्गस्य उपस्थितौ णत्वं भवति। अतः प्र प्लस् नश्यति इत्यत्र प्रणश्यति इति भवति, प्रणश्यति इति न भवति। तत्र मूलः धातुः णोपदेशः अस्ति, अतः प्र इत्यस्य उपस्थितौ नकारस्य णत्वं भवति, प्रणश्यति, प्रणमति, प्रणयति इति रूपाणि सिद्ध्यन्ति। कृदन्ते अपि प्रणितः, प्रणतः इति सर्वाणि रूपाणि अत्र भवितुम् अर्हन्ति। अनेन प्रकारेण अस्मिन् पाठ्ये पञ्च मुख्यानि सूत्राणि पाठितानि वर्तन्ते। अन्यानिपि बहूनि सूत्राणि सन्ति, तेषाम् अध्ययनं नापेक्षते, एतेषाम् अध्ययनं तत्र आवश्यकमस्ति। एतानि सर्वाणि सूत्राणि उक्त्वा अन्ते कश्चन एकः सूक्ष्मः विषयः उक्तः अस्ति। त्रिनाश इति शब्दः स्वीक्रियते चेत् अस्य शब्दस्य विषये एतेभ्यः किमपि सूत्रं न प्रवर्तते। नो चेत् अन्यानि अपि यानि सूत्राणि सन्ति तेभ्यः किमपि सूत्रं न प्रवर्तते। अतः अस्य शब्दस्य विषये णत्वं न भवति। त्रिणाशः इति रूपम् अनुचितं, त्रिनाशः इत्येव रूपं भवेत्। अस्य शब्दस्य विषये णत्वप्रकरणस्य किमपि सूत्रं णत्वं कारयितुं समर्थं नास्ति। अतः अत्र त्रिनाश इति शब्दे णत्वं न भवति इति निर्देशः तत्र अन्ते कृतः अस्ति। अनेन प्रकारेण अस्मिन् पाठे पञ्चसूत्राणि, णत्वप्रकरणस्य पञ्चसूत्राणि उक्त्वा त्रिनाश इत्यत्र एतेभ्यः कस्यापि प्रयोगः न भवति इति स्पष्टीकृतं दृश्यते। अत्रैव भवतां पुस्तके विद्यमानः एकविंशत्यधिकशततमः पाठः समाप्तः। किञ्च अत्रैव अस्माकम् आवल्यां विद्यमानं तृतीयं प्रकरणं शब्दसाधुत्वचिन्तनम् इति अपि समाप्तम्। So there is a question, will natvam also happen because of nami shashti bahuvachanam? Oh, here, of course, yeah, vibhakti pratyayasya nakarasya ityukte tritiya ekavachanam shashti bahuvachanam. Ubhayatra. I just gave one example. Atra anyaha vibhakti pratyayah asti chedapi bhavitum arhati. Oh, okay. So in the same way here also I gave only one example of numagama. I gave one example. So each where I'm just listing down one example. That's it. सो तत्र एकः प्रश्नः पृष्टः अस्ति, व्रीहिवाप इत्यस्य शब्दे तत्र तृतीया एकवचनं किम् अस्ति? व्रीहिवापेण नो चेत् व्रीहिवापेन इति उभयथा भवति। यू कैन गो टू दिस सूत्रं प्रातिपदिकान्तनुं विभक्तिषु च। अत्र व्रीहिवापेण व्रीहिवापेन इति उभयथा दत्तम् अस्ति। व्रीहिवापः इत्युक्ते टू sow the rice in the ground, to put the rice grains in the ground. व्रीहिवापः, तत्र व्रीहिवापेण व्रीहिवापेन इति उभयथा भवति।